श्रीमातृपञ्चकं शङ्कराचार्य। अथ श्रीमातृपञ्चकम्। मुक्तामणित्वं नयनं ममेति राजेति जीवेति चिरसूतत्वम् इत्युक्तवत्यास्तव वाचि मातः ददाम्यहं तण्डुलमेव शुष्कम्। अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चै कृष्णेति गोविन्द हरे मुकुन्द इति जनन्ययाहो रचितोऽयमञ्जलिः। आस्तां तावदीयं प्रसूतिसमये दूर्वारशूलव्यथा नैरुच्यं तनुशोषणं मलमयि शय्या च सावंसरी। एकस्यापि न गर्भभारभरणक्लेशस्य यस्याक्षमः दातुं निष्कृतिमुन्नतोऽपि तनयस्तस्यै जनन्यै नमः। गुरुकुलमुपसृत्य स्वप्नकाले तु दृष्ट्वा यतिसमुचितवेषं प्रारुदो मां त्वमुच्चैः। गुरुकुलमथ सर्वं प्रारुदत्ते समक्षं सपदि चरणयोस्ते मातरस्तु प्रणामः। न दत्तं मातस्ते मरणसमये वा स्वधावानुदत्ता मरणदिवसे श्राद्धविधिना। न जप्त्वा मातस्ते मरणसमये तारकमनु रकाले सम्प्राप्ते मयि कुरु दयां मातुरतुलाम्। इति श्रीमच्छङ्कराचार्यविरचितं मातृपञ्चकम्।